नृसिंहकवचं नृसिंहकवचं भक्षे प्राह्लादीनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपत्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ज्ञात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृथास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्मालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितम् सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्ख्याशां पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्था स्फुरन् माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मथां सविनयम् स्तूयमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् मे शिरः पातु लोकरक्षात्मसंभवः सर्वगोपीस्तम्भवा सह पालां मे रक्षतु ध्वनिं नृसिंहोमे दृशौ पातु ्याग्निलोचनः स्मृतिं मे पातु न हरी मुनिर्वर्यस्तुतप्रियः नासां मे सिंहनासस्थु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्वन्दुवदना सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धो भूभरनान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंह पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्चा निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविधारणः नाभिं मे पातु हरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् ऊरु मनोभव जानु पातु जानुनी नररूपदृक् जङ्गे पातु धराभारा हर्तायुसौनुकेसरी सुरराजप्रदः पातु पादौ मेनुहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुं पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालास्तु नैरुतौ। पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्याम् सौम्याम्भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मुत्युर्नकेसरी इदं नृसिंहकवचं प्रह्लादमुकमण्डितं भक्तिमान्यः पटेन्नित्यम् सर्वपापैः प्रमुच्यते कुत्र बान्दनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्य संशयः सर्वत्रा जयमाप्नोति सर्वत्रा विजयी भवेत् भूम्यान्तरिक्षदिव्यानाम् ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूता विशापहरणं परं ब्रह्म राक्षसयक्षाणां दूरोत्सरणकारणं भुजे वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वं जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशच्च सहस्राणि पट्टे चुद्धात्मनां नृणां कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरे त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरुमन्त्रं नृसिंहाध्यानमाचरे तस्य रोगः प्रनश्यन्ति ये च सुकुक्षिसम्भवाः किमत्र बहुरूप नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्तु संशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हटन्तं रूप्यन्तं तापयन्तं दिवि भुवि क्षेपयन्तं क्षिपन्तम् रन्दं तं रोषयन्तं दिशि दिशसततं संहरन्तं भरन्तं वीक्षन्तं गूर्णयन्तं चरनिकरशतैर्दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराह्ने प्रह्लादोक्तं क्षीनृसिंहकवचम्